परमात्मने नमः। अथ एकादशोऽध्यायः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यद्वयुक्तं वचस्तेन मोहोऽयं विगतो मम। ॐ नमो भगवते वासुदेवाय स्वाहा। भवाप्रियो हि भूतानां स्तुतो विस्तरशो मया त्वत्तः कमलपत्रास्य माहात्म्यमपि चाव्ययम्। एवमेतदथात्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तमा। मन्यसे यदि तत्सत्यं मया द्रष्टुमिति प्रभो योगेश्वरगतो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। पश्यादित्यामसो रुद्रास्त्रिनो मरुतस्तथा बहून्यदष्टुपूर्वाणि पश्यश्चर्याणि भारत। जगत्कृत्स्नं पश्याद्यसचराचरं मम देहे गुणाके सदृशान् द्रष्टुमिच्छसि। त्वं सत्यसे दृष्टुमनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षु पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनमनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्युतायुधम्। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवमनन्तं विश्वतोमुखम्। दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भः सदृशी सा स्याद्भासस्तस्य महात्मनः। त्रेकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देव देवस्य शरीरे पाण्डवस्तदा। प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थ ऋषीश्च सर्वानुरगांश्च दिव्यान्। अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वं सर्वतोऽनन्तरूपं नन्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप। किरीटिनं गदिनं च कृणं च तेजोरसिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तं दिक्पालनरकद्युतिमप्रमेयम्। त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययस्ताश्वतधर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे भुवः।
पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशाश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सूरसङ्घा विसन्ति केचिद्धिता प्राञ्जलयो गृह्णन्ति स्वस्तीत्यक्त्वा माहर्षि सिद्धसङ्घा स्तुवन्ति त्वां स्तुतिविपुष्कलाभिः वसवो ये च सद्या विश्वेऽस्मिनो मरुतस्तोष्मपाश्च गन्धर्वजक्षासुरसिद्धसङ्घा वीक्षन्ते त्वां विस्मतास्तैव सर्वे रूपं महद्ये बहुवक्त्रनेत्रं महाबाहो बहुबाहोरुपादं बहोदरं बहुदष्ट्राकरालं दृष्ट्वा लोकः प्रव्यथितास्तथाहम् नभःस्पृशं दीप्तमनेकवर्णं व्याप्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्राप्यथितान्तरात्मा धृतिं न विन्दामि समं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शरणं प्रसीद देवेश जगन्निवास अमी च त्वां धृष्टराष्ट्रस्य पुत्रः सर्वे सहैवावनिपालसङ्गे भीष्मो द्रोणः सूतपुत्रस्तथाशो सहस्मदीयैरपि योगमुख्यैः भक्त्राणि ते परमाणा विशन्ति नष्टाकरालानि भयानकानि केचिद्विलग्नावसनान्तरेषु सन्दृश्यन्ते चोर्मितेयोत्तमाङ्गैः नदीनां बहवोऽम्बुवेगः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामी नरलोकवीरा विसन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विसन्ति नासाय समृद्धवेगः तथैव नासाय विसन्ति लोका स्तवापि वक्त्राणि समृद्धवेगः लेह्यसेव्यसमानसमन्ता लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भासास्तवुग्रः प्रतपन्ति विष्णो अस्याहिमेको भवनुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् भगवानुवाच कालोऽस्मि
देवास्थितः पात्यनिकेषु योधः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रुन्मुञ्च राज्यं समृद्धम् मयैव्यते निहतः पूर्वमेव निरमात्रं भवसाभ्यसाचिन् गुणं च भिस्मं च जयद्रथं च कर्णं तथा ज्ञानपि योधवीरान् मया हतांस्त्वं जहिमा व्यथिष्ठा युद्धस्य जेतासि रणे सपत्नान् सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटा नमस्कृत्वा भूय एवाह कृत्स्नं स्थगतगतं हितभिदः प्रणम्य अर्जुन उवाच स्थने हृषीकेश तव प्रकृत्या जगत्प्रभुस्यत्यनुराज्यते च रक्ष्यांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घः तस्माच्च तेन नमिरन्महात्मन् गरीयसे ब्रह्मणोऽप्यधिकर्त्रे अनन्तदेवेश जगन्निवास त्वमाक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराण त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्जमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोषि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता माहिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चापहासार्थमसत्कृतोऽसि विहारसद्यासोजनेषु एकोऽतवाप्योच्युत तत्समस्यं तच्छामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समस्याभ्यधिककुतोऽन्यो लोकत्रयेभ्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादयित्वा महमीसमिड्यं पितेव पुत्रस्य सखेव सख्योः प्रियः प्रियायाः हसि देव सोढुम्
तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास कीर्तिनं गादिनं चक्रहस्त इच्छामि त्वं द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् वेदयज्ञाध्ययनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर माते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिदं ममेदं व्यपेतभिः प्रीतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न तेऽध्यया शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा ज्ञात्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रविष्टुं च परन्तप कर्म कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यस्तमामेति पाण्डव ॐ तत्सर्वे श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगः एकादशोऽध्यायः।